गजेन्द्रमोक्ष श्रीशुको वाच एवं व्यवसतो बुद्धिया समाधाय मनोहृदे जजाप परमं जाप्यं प्राज्ञजन्मन्युशिक्षितं गजेन्द्र उवाच ॐ नमो भगवते तस्मै यत्येतच्चिदात्मकं पुरुषायादिबीजाय परेशाय विधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परमाश्च परस्तं प्रपद्ये स्वयं भुवं यस्मात्मनेदं निजमायार्पितं क्वचिद्विभातं क्वचित्तत्तिरोहितम् अवदृक्यसाक्षिभयं तदीक्षते सामात्ममूलोमवतो मां परात्परः कालेन पञ्चत्वमिति सुकृष्णो लोकेषु बालेषु च सर्वितेषु तस्मात् तदासीद् गहनं गभीरं यस्ततस्य पारेभिः विराजते विभुः न यस्य देवार्षयापदं विदुर्जन्तुः पुनाको हरति गन्तुमीरुतं यथा नटस्याकृतभिर्विचेष्टितो दुरत्तयानुक्रमण समावतु दिदृक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गमुनयः सुसाधवः चरन्तलोकव्रतमब्रडम्बने भूतात्मभूतासुहृदा समे गतिः न विद्यते यस्य न जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्यपसम्भवायः स्वमायया त्वान्निर्कालवृक्षति तस्मै नमः परेशाय ब्रह्मणानन्तसक्तये आरूपायोपरूपाय नमः आश्चर्यकर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदूराय मनश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्यण्यविपश्चिता नमः केवलनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तोभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणसन्तुष्टे सर्वप्रत्ययहेतवे असताच्छाय योक्ताय सदा भासाय ते नमः नमो नमस्ते अखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वागमाम्नाय महर्णवाय नमोपवर्गाय परायणाय गुणारणिच्छिन्नचिदुष्माय तक्षोभिविस्फूर्जितमानसाय नैष्कर्मभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि मातृप्रपन्ना पशुपाशविमोक्षणाय मुक्ताय भूरिकरुणाय ननूलनाय स्वांशेन सर्वतनुभृन्मनसि प्रतीत प्रत्यग्दृशे भगवते ब्रियते नमस्ते आत्मात्मजाप्त गृहवित्तजने सुसक्तेर्दुष्प्राप्रणाय गुणसङ्गविवर्जिताय मुक्त्वात्मभिस्वहृदये परिभाविताय ज्ञानात्मने भगवते नमः ईश्वराय यं धर्मार्थकामविमुक्तकामा भजन्त इष्टां गतिमापनवन्ति किं त्वाशिशोरत्यपि देहमभ्यं करोत दे मे तद्भ्रमयो विमोक्षणम् एकान्तिनो यत् न कञ्चनार्थं
वांछन्ति येवे भगवत् प्रबन्नाः अत्यद्भुतं तच्चरितं सुमंगलं गायन्त आनंद समुद्रमग्नः तमक्षरं ब्रह्म परम्परेश मव्यक्तमाध्यात्मभुयोगगम्यम् अतीन्द्रियं सूक्ष्मिवाति दूर मनन्तमाद्यं परिपूर्णमीड्ये यस्य ब्रह्मादयो देवा वेदालोकाश्चराचराः नामरूपविभेदेन फलभ्या च कलया कृताः यथार्चो सग्ने सवितुर्गर्भस्तयो नर्यान्त सन्त्यात्सकृतस्वरोचिषाः तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनः कान् शरीरसर्गः स वै स न वेदसुरामर्त्यर्यङ्घ्रि नास्त्री न साडोन्नपमान जन्तुः नायं गुणाकर्म न सन्त चासन् निश्चेदशेषो जयदादिशेषः जिजीविषेनाहमित्यामुह्यकी मन्तर्बहिश्च व्रतयोभ्ययोन्या इच्छामि कालेन यस्य बिल्बव तस्यात्मलोकावरुणस्य मोक्षं सोऽहं विश्वसजं विश्व अविश्वं विश्ववेदजं विश्वात्मजं ब्रह्म प्रणतोऽस्मि परं पदं योगरन्ध्रकर्माणो हृदि योगविभाविते योगिनोऽयं प्रपश्यन्ति योगेशं तं नतोम्यहं नमो नमस्तुभ्यमसगीयवेग शक्तित्रयायाखिलधीगुणाय प्रपन्नबालाय दुरन्तशक्तये कदिन्द्रियाणामनवाप्यवर्त्मने नायं वेतस्वात्मानं यच्छक्त्यार्हन्धियाहृतं तं दुरत्यमहात्म्यं भवतामितोऽस्म्यहं श्रीशुको वाच एवं गजेन्द्रमपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गविधाभिमानः नेते यदोप्यस्रपदो निरिततात्त्वात् तत्राखिलामरवयो हरिराविरासीत् तन्तद्वार्तमुपलभ्य जगन्निवासः स्तोत्रं निशम्यति विजयी सह सन्तु बुद्धिः छन्दोमयेन गरुडेन समुह्यमानः चक्रायुधोभ्य गदमाशयतो गजेन्द्रः शन्तासर्युत्योरुवरेण गृहीतार्थो दृष्ट्वा गरोमतिखं खपादचक्रम् उक्षिप्तजाम्बुजगरं गिरमाह गृच्छन् नारायणोऽखिलगुरोर्भगवन्नमस्ते तं वीक्ष्य पीडात्मजजा सहसावतीर्य साग्राह्यमाशु सरसा कृपयोज्वहार गृहाद्विपाटित्मुखरणा गजेन्द्रं सम्पश्यतां हरिमूचतदस्त्रियाणाम् ॐ इति गजेन्द्रमोक्षं सम्पूर्णम्।